बन्धीनि मनुष्यलोके न रूपमस्य तत्फलभक्तेनान्त न चार्देन च सम्प्रतिष्ठा अश्वत्थमेन सुवीरेणुमूलम् असङ्गशस्त्रेण दृढेन चित्ता ततो पदं तत्परिमार्गितव्यं यस्मिन् गतार निवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये जात प्रवृत्ति प्रसिता पुराणी निर्माणमोहाजितसङ्गदोषा आध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गै गच्छन्तमुक्ता पदमभयङ्करा नतमनाथाशयते सूर्यदशाशङ्कनभावः जगतां विवर्तते तदम्बरमहम् मायं सजीवलोके जीवभूतनाथ मनसशानीन्द्रियाणि कपिशानि वर्तते शरीरसदयमिति श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्तरामो स्वस्थितं वापि